अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। बिहार राज्ये प्रथमचरणाय निर्वाचनप्रचारः अवसितः। अद्य मतदानकेन्द्रेषु प्राप्नुयात् निर्वाचनायोगदलं। तावत् द्वितीयक्रमस्य निर्वाचनप्रचारमुद्दिश्य जेपी नड्डां राहुल गान्धिं च समेत्य अनेकेषां नेतॄणां निर्वाचनप्रचारः। वाणिज्योद्योग मंत्री पीयूष गोयलः न्यूजीलैंड देशं गतः अस्ति। स्वीयं समकक्षं सम्मिल्य भारत न्यूजीलैंड देशयोः मध्ये मुक्त व्यापार सन्धिम् अभिलक्ष्य चतुर्थस्तरीयः भवेत् वार्ताक्रमः। संयुक्त राज्य अमेरिका देशे ट्रम्प इत्येतस्य वाणिज्यिक कर प्रवर्तन प्रकरणे शीर्षन्यायालये अद्य समाचरितं स्यात् वादश्रवणम्। व्हाइट हाउस पक्षतः प्रकाशितं गतं वक्तव्यं। कस्यापि परिस्थितेः सम्मुखीकरणार्थं सज्जिताः वयम्। आर्थिक सुरक्षा विषयः एव देशस्य सुरक्षायाः विषयः। गुरुबाणी सुस्वरैः गुञ्जितः अथ दीपप्रकाशैः प्रकाशितः देशः। अद्य गुरुनानक जयन्तीं कार्तिकपूर्णिमावसरं च उपलक्ष्य श्रद्धा भक्तिसागरः अवलोकितं गतः। काशीनगरे तावत् सोत्साहं सम्मानिता स्यात् देवदीपावली पर्व। अन्ते तावत् मुम्बईनगरे वर्ल्ड कप इत्येतां प्रतियोगितां विजित्य दिल्लीं प्राप्तवत् विजेतृदलम्। विमानपत्तनस्थले हरमनप्रीत कौर दलस्य वाद्ययन्त्रैः समाचरितं भव्यं स्वागतम्। साम्प्रतं वार्ताः विस्तरेण। ऐषमः बिहार विधानसभा निर्वाचनाय प्रथमचरणात्मकं मतदानं नवंबर मासस्य 6 दिनाङ्के आयोजयिष्यते। तावत् प्रथमचरणात्मकाय मतदानाय निर्वाचनप्रचारः गतदिने अवसितः। एतस्मिन् चरणे 18 जनपदेषु व्यापृतेषु 21,100 आसनेषु मतदानि आयोजयिष्यन्ते। उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अद्य छत्तीसगढ़ प्रशासनेन समारब्धायाः महतारी वन्दन योजनायाः भूयोपि 69,00,000तः अपि अधिकाभ्यः महिलाभ्यः योजनायाः 21तमं धनराशिं प्रदद्यात्। एतासु लाभार्थी महिलासु अनेकसहस्रं तादृशाः महिलाः सन्ति याः हि खलु बस्तर संभागे निवसन्ति। अवधेयं यत् बस्तर संभागः छत्तीसगढ़ प्रशासन द्वारा संचाल्यमानेन माओवादोन्मूलनाभियानेन माओवाद दुष्प्रभावतः मुक्तः सञ्जातः अस्ति। बस्तर संभागवासिभ्यः एताभ्यः महिलाभ्यः प्रथमं तावत् एतस्याः योजनायाः लाभः प्रदास्यते। केरल राज्यस्य द्विदिवसीय यात्रायां गतः उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः गतदिने एव तिरुवनन्तपुरम स्थले श्री चित्रा तिरुनल आयुर्विज्ञान प्रौद्योगिकी संस्थानस्य भ्रमणं कृतवान्। अत्रावसरे उपराष्ट्रपतिः अस्य संस्थानस्य कर्मचारिणः सम्बोधयन् कथितवान् यत् अस्माकं मुख्यमुद्देश्यः 47,200 वर्षपर्यन्तं प्रमुखशक्तिकेन्द्रत्वेन निर्माणपरः अस्ति। We all know we want to be the superpower by 2047. And our Prime Minister's clarion call to achieve the target of Viksit Bharat by 2047. Whether we can has gone. Now everybody started believing we will, and India is going to be a Viksit Bharat by 2047. That is all because of institutions like you. तत्रैव उपराष्ट्रपतिः सीपी राधाकृष्णन् वर्यः अच्युत मेनन सेंटर फॉर हेल्थ साइंस स्टडीज इत्येतेन संस्थानेन आयोजितायाः विशेषप्रदर्शन्याः उद्घाटनमपि कृतवान्। एषा प्रदर्शनी श्री चित्रा तिरुनाल इंस्टीट्यूट फॉर मेडिकल साइंसेज एंड टेक्नोलॉजी इत्येतेन संस्थानेन अथ विभिन्नैः नवाचारयुतैः समवायैः विकसितेषु चिकित्सोपकरणेषु आधारिता अस्ति। श्रीलंका देशस्य विपक्षनेता साजिद प्रेमदासा इत्येषः भारतस्य केन्द्रीय वित्त प्रकरण मन्त्रिपदासीनां निर्मला सीतारमण वर्यां मिलितवान्।
अत्रान्तरे साजिद प्रेमदासाः संकटसमये अथ श्रीलङ्कायाः विकासयात्रायां भारतद्वारा श्रीलङ्कावासिभ्यः निरन्तरं प्रदत्तं गताय सहयोगाय केन्द्रीय वित्तमन्त्रिपदासीनायै निर्मला सीतारमणवर्यायै धन्यवादं प्रदत्तवान्। मेलनावधौ श्रीलङ्कादेशस्य आर्थिकपरिष्कारपरं विषयं समेत्य द्विपक्षीयार्थिकनिवेशसम्बन्धानां सुदृढीकरणपरेषु अनेकेषु विषयेषु अपि चर्चा समाचरिता। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूषगोयलः अद्य प्रभृति न्यूजीलैण्डदेशस्य यात्रायां भवेत्। स्वप्रवासावधौ पीयूषगोयलः न्यूजीलैण्डदेशस्य व्यापारमन्त्रिणा टॉड मैकक्ले इत्येतेन समं मुक्तव्यापारसहभागितां समाश्रित्य चर्चां समाचरेत्। अवधातव्यमस्ति यत् एषा यात्रा उभयोः देशयोः मध्ये व्यापार निवेश नवाचार सम्बद्धानां संवर्धनदिशि महत्वपूर्णा कथ्यते। केन्द्रीय मन्त्री पीयूष गोयलः न्यूजीलैण्ड प्रवासावधौ अनेकेषु उच्चस्तरीयेषु कार्यक्रमेषु अपि सहभागितां समाचरेत्। तदीयेषु कार्यक्रमेषु ऑकलैण्ड नगरे समायोक्ष्यमाणः न्यूजीलैण्ड भारत व्यापार मंचपरः कार्यक्रमः अपि सम्मिलितः अस्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः इस्राएल देशस्य विदेशमन्त्रिणं गिदोन सार इत्येतं मिलितवान्। भारत इस्राएल देशयोः विदेशमन्त्रिणोः मध्ये गतायाः प्रतिनिधिमण्डलस्तरीयवार्तायाः एतस्याः क्रमे उभौ नेतारौ द्विपक्षीयसम्बन्धानां संवर्धनार्थं बलं प्रदत्तवन्तौ। उभयोः देशयोः विदेशमन्त्रिणोः अध्यक्षतायां समायोजिते एतस्मिन् उपवेशने विदेशमन्त्री डॉक्टर एस जयशंकरः अभिव्यक्तवान् यत् उपवेशनावधौ उभौ नेतारौ आतङ्कवाद क्षेत्रीय सुरक्षा सदृशेषु विषयेषु चर्चां कृतवन्तौ। We have stood together in testing times, and we have created a relationship with a very high degree of trust and of reliability. Our two nations face a particular challenge from terrorism. It is essential that we work towards ensuring a global approach of zero tolerance to terrorism in all its forms and manifestations. तत्रैव डॉक्टर एस जयशंकरः गाजा संघर्षम् अभिलक्ष्य कथितवान् यत् भारतं शान्तियोजनायाः समर्थनं करोति अथ आशां करोति यत् एषा योजना स्थायि समाधानस्य दिशि मार्गं प्रशस्येत। India supports the Gaza peace plan and hopes that it paves the way for a durable and lasting solution. Excellency, your visit allows us to review our bilateral cooperation and assess the possibilities for further deepening it. The recent conclusion of our bilateral investment agreement is a notable step in that direction. संयुक्त राज्य अमेरिका देशे ट्रम्प इत्येतेन प्रवर्तिते वाणिज्यिककर प्रवर्तन प्रकरणे शीर्षन्यायालये अद्य वादश्रवणं समाचरितं स्यात्। अत्र विषये व्हाइट हाउस इति पक्षतः वक्तव्यं प्रकाशितं गतं, यत्र कथितमस्ति यत् वयं कस्यापि परिस्थितेः सम्मुखीकरणार्थं सज्जिताः स्मः। आर्थिकसुरक्षा विषयः एव देशस्य सुरक्षायाः विषयः अस्ति। अद्य समस्ते हि देशे गुरुनानक देवजी वर्यस्य 55,500तमी जयन्ती भक्त्या श्रद्धया च समाचर्यते। सिख धर्मावलम्बिनां जनानाम् एषः प्रथमः गुरुः गुरुनानक देवजी वर्यः सर्वदा समाजाय समानतायाः, सेवायाः अथ मानवतायाः सन्देशं प्रदत्तवान् आसीत्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः गुरुनानक देव जयन्तीम् उपलक्ष्य पूर्वसन्ध्यायां देशवासिभ्यः शुभकामनाः प्रदत्तवती। राष्ट्रपतिवर्यया स्वीये सन्देशे प्रकाशितं यत् गुरुनानक जयन्त्याः पावने अवसरे अहं भारते विदेशेषु च निवसद्भ्यः भारतीयेभ्यः विशेषतः सिख धर्मावलम्बिभ्यः भ्रातृभ्यः भगिनीभ्यः च हार्दिकान् शुभकामनाः ददामि। एषः अवसरः अस्मान् गुरुनानकदेववर्यस्य आदर्शान् मूल्यानि च आश्रयितुं प्रेरयति अथ सुष्ठु समाजस्य निर्माणदिशि अस्माकं मार्गदर्शनं करोति। गुरुनानकदेववर्यस्य सन्देशः अस्मान् शिक्षयति यत् सत्य न्याय करुणाधारितं जीवनमेव सफलतायाः सत्यमार्गरूपं जीवनम् अस्ति।
तत्रैव अद्य कार्तिकपूर्णिमायाः पर्व समग्रे हि देशे गङ्गास्नानेन समं परिपाल्यते। तावत् कार्तिकपूर्णिमायाः शुभावसरे एतस्मिन् हरिद्वार वाराणसी प्रयागराज सदृशेषु पवित्रस्थलेषु गङ्गास्नानं कुर्वन्ति श्रद्धालवः। मान्यता इयमस्ति यत् गङ्गास्नानेन पापेभ्यः मुक्तिः सम्प्राप्नोति। वाराणसी सा नगरी यत्र शिवः निवसति, यत्र प्रत्येकं पर्व भक्तेः उत्सवत्वेन आमान्यते, परञ्च देवदीपावल्याः पर्वणः दृश्यं मनोहरं भवति। तावत् देवदीपावल्याः शुभावसरे समग्रा हि काशी नगरी दीपैः समं सज्जिता भवति। क्रीडावार्तायां मुम्बईनगरे वर्ल्ड कप इत्येतां प्रतियोगितां विजित्य भारतीयं महिला क्रिकेट् वृन्दं गतदिने दिल्लीं प्राप्तवत्। विमानपत्तनस्थले हरमनप्रीत नेतृत्वयुतस्य दलस्य वाद्ययन्त्रैः भव्यं स्वागतं समाचरितं गतम्। एतेन सहैव वार्ता संस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।